नमस्कारः। ज्योतिषगणितस्य स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पाठः वर्तते स वर्तते 10मः पाठः भास्कराचार्यः। एवञ्च यत् खलु पत्रं वर्तते तद्वर्तते 16 पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। वस्तुतः मित्राणि वयं जानीमः यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते, अर्थात् प्रयोजनं विहाय न कोऽपि जनः कस्मिन्नपि कार्ये उद्यतो भविष्यति। तर्हि वयं सुबुद्धाः कथं कस्मिन्नपि कार्ये उद्यतो भविष्यामः प्रयोजनं विहाय। अतः प्रयोजनं तु वस्तुतः प्रयोजकरूपेण कार्यं करोति, यस्तु जनानां कृते विषयं वा विषयाः तत्र निर्धारयति। अनेनैव उद्देश्येन तत्र पाठस्यास्य कानि च अङ्गानि सन्ति, पाठस्यास्य अध्ययनेन को लाभः भविष्यति वा पाठस्य पठनात् कः लाभः भविष्यति वा किं कर्तुं समर्थः भविष्यामि, अस्यापि ज्ञानं भवति। वस्तुतः तेनैव प्रकारेण अत्रापि पाठस्यास्य कानिचित् उद्देश्यानि पाठस्य अध्ययनात् पूर्वं प्रतिपादितानि सन्ति। यथा यः खलु पाठः पठिष्यति स तु भास्कराचार्यस्य परिचयज्ञाने एवं वंशावलीज्ञाने च दक्षः भविष्यति। एवञ्च भास्कराचार्यस्य ये ग्रन्थाः सन्ति तेषामपि प्रतिपादने कुशलः भविष्यति। वस्तुतः मुख्यत्वेन सिद्धान्तशिरोमणिग्रन्थस्य परिचयप्रतिपादने चतुरः वा प्रवीणः भविष्यति। अनेनैव प्रकारेण लीलावती, बीजगणित, ग्रहगणित, गोलाध्यायादिग्रन्थानां परिचयः तेषां वर्णविषयाणां ज्ञाने च चातुर्यं प्राप्स्यति। तदनन्तरं भास्करेण रचितः यः खलु ग्रन्थः वर्तते कर्णकुतूहलाख्यः, तस्यापि परिचये वा तस्मिन् ग्रन्थे के विषयाः वा कानि च तत्त्वानि सन्ति तेषामपि प्रतिपादने विवेचने च दक्षः भविष्यति, कुशलो भविष्यति। यथा वयं जानीमः यत् सिद्धान्तज्योतिषस्य क्षेत्रे भास्करदेव इव भासमानः भास्कराचार्यः जगत्विश्रुतः विद्वान् आसीत्। अस्य आचार्यस्य जन्म 137 अभवत्। उक्तञ्च सिद्धान्तशिरोमणौ रसगुणपूर्णमयि समसकनिपसमये भवनममोत्पत्तिः, अर्थात् अस्य जन्मस्थानं सह्याद्रिक्षेत्रे विज्जडवीडसंज्ञके वा ग्रामे आसीत्। आचार्योऽयं शाण्डिल्यगोत्रीयो ब्राह्मणः आसीत्। अस्य पितुः नाम महेश्वरः आसीत्, यः भास्कराचार्यं पठितवान्। उक्तञ्च सिद्धान्तशिरोमणौ यत् आसीत् सह्यकुलाचलाश्रितपुरे त्रैविध्यविद्वज्जने साधुर्नानासज्जनधाम्नि विज्जडविडे शाण्डिल्यगोत्रो द्विजः श्रौतस्मार्तविचारसारचतुरो निःशेषविद्यानिधिः साधूनामवधिर्महेश्वरकृतिर्दैवज्ञचूडामणिः तज्जस्तच्चरणारविन्दयुगलप्राप्तप्रसादः सुधीर्मुग्धोद्बोधकरं विदग्धगणकप्रीतिप्रदं प्रस्फुटम् एतद्व्यक्तसदुक्तियुक्तिबहुलं हेलावगम्यं विदां सिद्धान्तग्रथनं कुबुद्धिमथनं चक्रे कविर्भास्करः। अस्य तात्पर्यमस्ति यत् सह्यगिरिक्षेत्रे बिज्जडवीडस्थाने शाण्डिल्यगोत्रीयः द्विजः निवसति स्म। तस्मिन् कुले स्मृतिविद्यासु निष्णातः अतीव सज्जनः पुण्यात्मा च ज्योतिषशास्त्रे पारङ्गतः महेश्वरो अभवत्। तस्य महेश्वरसंज्ञकस्य ब्राह्मणस्य यः भास्कराचार्यस्य जनकः आसीत्, चरणयोः कृपाप्रसादात् ज्योतिषस्य ज्ञानं प्राप्य भास्करः कवि सिद्धान्तग्रन्थं प्रणीतवान्। स ग्रन्थः मुग्धजनानाम् उद्बोधकरः एवञ्च गणिते कुशलविदुषः प्रीतिदायकः। स्पष्टरूपेण बहुभिः युक्तिभिः विषयस्य प्रतिपादकः अतीव सरलतया
विषयस्यावबोधकः वर्तते। अस्मिन्नेव क्रमे चेत् वंशावली प्रसंगे विचार्यते तदा सह्यपर्वतस्य क्षेत्रे पाटणसंज्ञकग्रामो विद्यते। तत्र देवमन्दिरतः एकः शिलालेखः प्राप्तो भवति। तस्मिन् शिलालेखे भास्कराचार्यस्य वंशावली प्राप्यते। वंशावली एवमस्ति यत् भास्कराचार्यात् पूर्वपुरुषः महेश्वरः पिता, मनोरथः पितामहः, प्रभाकरः प्रपितामहः, प्रपितामहात् पूर्वपुरुषाः ये सन्ति तेषामपि अत्र वर्णनं वर्तते। अर्थात् गोविन्दः प्रपितामहस्य पिता चतुर्थः पूर्वपुरुषः भास्करभट्टः, तस्य पिता पञ्चम पूर्वपुरुषः, एवमेव त्रिविक्रमः षष्ठः पूर्वपुरुषः, एवञ्च भास्करोत्तरः जनः लक्ष्मीधरः भास्करस्य पुत्रः, अंगदेवः भास्करस्य पौत्रः। तत्र भास्कराचार्यस्य यदि कृति प्रसंगे विचार्यते अर्थात भास्कराचार्यस्य के च कृतयः सन्ति तस्यापि वर्णनम् अत्र मया संस्थाप्यते। भास्कराचार्यस्य प्रमुखग्रन्थौ स्तः सिद्धान्तशिरोमणिः कर्णकुतूहलञ्च। सिद्धान्तशिरोमणिः तत्र चतुर्भागेषु विभक्तः वर्तते। अस्य प्रत्येकभागः पृथक् ग्रन्थरूपेण प्राप्यते। एतद् एवम् अस्ति, पश्यन्तु तावत् क्षेत्रेऽस्मिन् पाटिगणितं तत्तु लीलावती ग्रन्थः, बीजगणितं ग्रहगणितं वा गणिताध्यायः, तदनन्तरं गोलाध्यायः। पाटिगणितं लीलावती इत्याख्यस्य वा इत्यस्मिन् सम्बन्धे अत्र व्याख्यानं मया प्रस्तूयते। सिद्धान्तशिरोमणिग्रन्थस्य पाटिगणितभागः लीलावती संज्ञया प्रसिद्धोऽस्ति। लीलावती इति संज्ञा कथमभवत्? केचित् विद्वांसः वदन्ति यत् भास्कराचार्यस्य या पुत्री, भास्कराचार्यस्य या दुहिता लीलावती इत्याख्या आसीत्। अपरे कथयन्ति लीलावती तस्य गृहिणी आसीत्। अस्या कृतेः भास्कराचार्यः ग्रन्थममुं रचितवान्। अस्मिन् ग्रन्थे 870 पद्यानि सन्ति। विषयस्य स्पष्टीकरणार्थं गद्यस्यापि प्रयोगो दृश्यते। पद्येषु भास्कराचार्यस्य सरसकवित्वं सम्मुखं समायाति। वस्तुतः लीलावती ग्रन्थस्य के च सन्ति वर्णविषयाः पश्यन्तु तावत् आलेख्येऽस्मिन्। यत् प्रथमं तु धातु भूमि अन्नादिकानां मापनस्य पारिभाषिकशब्दाश्च सन्ति। यथा द्रोणोमानं किं, तथा च पणस्य किं परिमाणम्, अनेन प्रकारेण समेषां सुवर्णपदेन किम् अवबुध्यते इत्यादिकानां समेषां विषयाणामपि अत्र महद्विवेचनं वर्तते। तदनन्तरं दशगुणोत्तराणाम् अङ्कानां नामानि यथा 10, 100, सहस्रतः अन्त्यमध्यपरार्धपर्यन्तानि अङ्कानां नामानि पठितानि सन्ति। तदनन्तरं परिकर्माष्टकम् अर्थात् अंतर्गुण भाग वर्ग वर्गमूल घन घनमूलानां सूत्राणि उदाहरणानि च सन्ति। तदनन्तरं वर्तते भिन्नपरिकर्माष्टकम्। अस्मिन्नेव भिन्नसम्बन्धी विषयाः निर्धारिताः सन्ति यत् भिन्नानां धनं ऋणं केन प्रकारेण कर्तव्यम्। तदनन्तरं वर्तते शून्यपरिकर्माष्टकम् अर्थात् शून्यसम्बन्धी प्रश्नाः ये सन्ति तत्सम्बन्धिन यानि कर्माणि सन्ति तेषामपि विवेचनम् अत्र वर्तते। तदनन्तरम् इष्टकर्म, तदनन्तरं त्रैराशिकम्। त्रैराशिके सम्बन्धे यदा कोऽपि वक्तुं शक्यते द्विज्यायां कुज्या लभ्यते तदा त्रिज्यायां किमिति, अनेन प्रकारेण त्रैराशिकस्य व्यवहारो भवति। तदनन्तरं पञ्चराशिगणितं, श्रेणीगणितं, तत्र खात राशि कुट्टक छाया व्यवहारादयः अध्यायाः सन्ति। वस्तुतः भास्करस्य प्रमुखवैशिष्ट्यं वर्तते दशमलवपद्धतिः। भास्कराचार्यः लीलावत्यां दशमलवपद्धतिम् अधिकृत्य स्वमतं प्रस्तुतवान्। अस्मिन् प्रसंगे भास्करेण उक्तं यत् वर्गेण महतेष्टेन हताच्छेदांशयोर्वधात् पदं गुणपदच्छिन्नभुक्तं निकटं भवेत्। अनेनैव प्रकारेण अस्यापि तात्पर्यमस्ति यत् हरभाजयोः गुणनफलं महतः
इष्टस्य अंकस्य वर्गेण गुणनं कुर्यात्। प्राप्तस्य गुणनफलस्य अंकस्य मूले महतः अभीष्टांकस्य मूलेन भागं कुर्यात्। अनेन अभीष्टस्य अवर्गांकस्य मूलस्य ज्ञानं भवति। मूलोऽयं सूक्ष्मः वा सूक्ष्मासन्नो भवति। तत्र चतुर्भुज क्षेत्रफलं वृत्तक्षेत्रफलं च इदमपि विशिष्टत्वं वर्तते। भास्कराचार्यस्य मतानुसारं चतुर्भुज क्षेत्रे चतुर्भुजानां प्रमाणं नीयते, सत्यपि तेषां करणानां स्थितिः नियतं न भवति। करणानां नियत स्थित्यभावे लम्बमानेष्वपि प्रभावो भवति। तस्मात् चतुर्भुजस्य क्षेत्रफलं समानं न भवति अपितु विविधप्रकारकं भवति। ऋते च भास्कराचार्यः वृत्तक्षेत्रफलं पृष्ठफलं गोलक्षेत्रं घनफलादिकं विवेचितं। सः वृत्तस्य परिधिव्यासयोः सम्बन्धः 7.22 भवति इति मन्यन्ते। सः कथयति यद् व्यासे भनन्दाग्निहते विभक्ते खबाण सूर्यैः परिधिः स सूक्ष्मः 22 वृत्तेऽथ शैले स्थूलोऽथवा स्यात् व्यवहारयोग्यः। अयं श्लोकः लीलावतीत्याख्यस्य ग्रन्थे क्षेत्रव्यवहाराध्याये 40 स्थाने वर्तते। तात्पर्यमस्ति यत् व्यासस्य प्रमाणं कृत्वा यदि परिधिं मापयेत् तर्हि परिधेः आयामः व्यासस्य आयामतः 22/7 वा 7 भवति। अस्य आसन्नमानं ग्रीक भाषायां पायिपदेन व्यक्तं भवति। ततः सरानयनं। तत्र सरः नाम किं? वस्तुतः सिद्धान्तस्कन्धे सरस्य व्यवहारः द्वयोः बिम्बयोः केन्द्रान्तरत्वेन गृह्यते। लीलावती ग्रन्थे सरानयन पद्धतिः अस्मिन् श्लोके प्राप्यते यत् ज्याव्यासयोगान्तरघातमूलं व्यासस्तदूनो दलितः सरः स्यात् व्यासाच्छरो नाच्छरसङ्गुणाच्च मूलं द्विनिघ्नं भवति यः जीवा। जीवार्थवर्गे सरभक्तयुक्ते व्यासप्रमाणं प्रवदन्ति वृत्ते। तथा च अनेन प्रकारेण अत्र श्लोकस्य प्रतिपादनं वर्तते। लीलावतीत्याख्यस्य ग्रन्थे क्षेत्रव्यवहाराध्याये 43 एवं 44 श्लोके। तात्पर्यमस्ति यत् जीवाभ्यासयोः योगस्य पार्थक्यस्य च यद्गुणनफलं भवति तस्य मूलं व्यासात् आहरेत्। तस्य अर्धमानेन सरः भवति। व्याससरयोः पार्थक्यं सरेण गुणितं कुर्यात्। जीवायाः अर्धभागस्य वर्गे सरेण विभज्येत्। अनेन यल्लब्धिः भवेत् तत्र सरं योजयेत्। अनेन वृत्तस्य व्यासं जानीयात्। तदनन्तरम् आयाति बीजगणितं। बीजगणितस्य चेत् सम्बन्धे यदा विचार्यते तदा बीजगणितस्य मङ्गलाचरणे एव उक्तम् उत्पादकं यत् प्रवदन्ते बुद्धेरधिष्ठितं सत्पुरुषेण सांख्याः। अर्थात् भास्कराचार्यः सांख्यमतस्य अनुयायी आसीत्। अयं वा इदं बीजगणितं सिद्धान्तशिरोमणि ग्रन्थस्य अपरभागः बीजगणितं वर्तते। ग्रन्थेऽस्मिन् 13 पद्यानि सन्ति। ग्रन्थभागेऽपि प्राप्यते, गद्यभागेऽपि प्राप्यते। ग्रन्थस्यास्य प्रमुखप्रतिपाद्यविषयाः एवं सन्ति। पश्यन्तु तावत् बीजगणितं धनात्मक संख्यानां ऋणात्मक संख्यानां च योगः वियोगः आहरणं वा। तदनन्तरं गुणनं विभजनं च। तदनन्तरं वर्गवर्गमूलश्च। तदनन्तरं शून्यस्य संकलनं वियोगश्च। अव्यक्तादीनां संकलनं वर्गवर्गमूलञ्च। कुट्टकवर्गप्रकृतिः चक्रवालादिकञ्च। एकवर्णसमीकरण अव्यक्तवर्गसमीकरण अनेकवर्णसमीकरण अनेकवर्णमध्यमाहरण भावितादिकम् एते अनेके विषयाः सन्ति। एतेषु कुट्टकगणितं वर्गप्रकृतिः चक्रवालगणितम् एकवर्णसमीकरण तत्र वर्णात्मकम् अव्यक्तराशेः गणितं भावितगणितञ्च विशेषेण उल्लेखनीयानि सन्ति। एतेषां सर्वेषां प्रतिपादनं सूत्रैः उदाहरणैश्च ग्रन्थेऽस्मिन् कृतमस्ति। तदनन्तरं वयं जानीमः यत् गृहगणितम् अस्य अपरनाम गणिताध्यायोऽपि वर्तते। ग्रन्थेऽस्मिन् खगोलशास्त्रस्य प्रतिपादनं प्रमुखतया प्राप्यते।
अस्य ग्रन्थस्य 12 भागाः सन्ति। तेषाम् अभिधानम् अधिकार इति नाम्ना भवति। ग्रन्थस्य 12 अधिकाराः एवं सन्ति, पश्यन्तु तावत्। मध्यमाधिकारः, स्पष्टाधिकारः, त्रिप्रश्नाधिकारः, पर्वसम्भवाधिकारः, चन्द्रग्रहणाधिकारः, सूर्यग्रहणाधिकारः, ग्रहच्छायाधिकारः, उदयास्ताधिकारः, चन्द्रशृङ्गोन्नति अधिकारः, ग्रहयुत्यधिकारः, भग्रहयुत्यधिकारः, पाताधिकारश्च। तत्र मध्यमाधिकारे वस्तुतः मध्यमपदार्थानां वर्णनं वर्तते। तत्र के च सन्ति मध्यमपदार्थाः वा मध्यपदार्थाः, अर्थात् तत्र वस्तुतः सिद्धान्तशिरोमणेः आरम्भः वा तस्य मङ्गलाचरणे भास्कराचार्यः सूर्यं नमति वा सूर्यं प्रति तत्र प्रणमाञ्जलिं निवेदयति। तद् भास्करेण कथ्यते यत् यत्रत्रातुमिदं जगज्जलजिनी बन्धौ समभ्युद्गते ध्वान्तध्वंसविधौ विधौ तविनिमन्निःशोष दोषोच्चये वर्तन्ते क्रतवः शतक्रतुमुखा दिव्यन्ति देवा दिवि द्राङ्नः सूक्तिमुचं व्यनक्तु सह गिरं गिरवाणवन्द्योरभिः। मङ्गलाचरणं कृत्वा भास्करस्तु कालस्य विषये किञ्चित् वक्ष्यते भास्करेण, अर्थात् तत्र कालस्य के च भेदाः सन्ति, केन प्रकारेण सावनदिनोपपत्तिर्भवति, केन प्रकारेण चान्द्रदिनोपपत्तिर्भवति, केन प्रकारेण तत्र नक्षत्रदिनानाम् उपपत्तिः भवति। तदनन्तरं तस्मिन् मध्यमाधिकारेपि बहवः उपाध्यायाः सन्ति। तेषु उप अध्यायेषु यथा प्रत्यब्दशुद्धिः, तत्र ग्रहानयनाध्यायः, प्रत्यब्दशुद्धिः, तदनन्तरम् अधिमासादिनिर्णयः, अनेन प्रकारेण बहवः अध्यायाः सन्ति। येषां विवेचनं मध्यमाधिकारे वर्तते। पुनः स्पष्टाधिकारे वस्तुतः अस्पष्टग्रहाणाम् आनयनार्थम् अधिकारस्य प्रयोजनं वर्तते। स्पष्टाधिकारस्य आरम्भाद् एव आचार्यभास्करेण वक्ष्यते यत् यात्रा विवाहोत्सवजातकादौ खीटस्फुटैरेव फलस्फुटत्वं स्यात् प्रोच्यते तेन नभश्चराणां स्फुटक्रियादृग्गणितैककृत्या। अर्थात् अधिकारस्य किं प्रयोजनं वर्तते, प्रयोजनम् उद्दिश्य आचार्य भास्करेण कथ्यते यत् यात्रा विवाह उत्सव जातकादि प्रभृति कर्म तत्र प्रभृतीनां वस्तुतः सार्थकता तदा भवति यदा अस्पष्टग्रहाः दिक्तुल्यतां यान्ति। अतः अधिकारस्य प्रयोजनमिदं यत् ये मध्यमग्रहाः सन्ति तेषां स्पष्टीकरणं भवेत्। अतः ग्रहाणां स्पष्टीकरणार्थे अत्र ज्यासाधनं, ज्यातः धनुसाधनं, तत्र ग्रहाणां परिधयः, भुजकोट्यादीनां साधनं, मन्दफलानयनं, शीघ्रफलानयनं, पुनः स्पष्टग्रहम् अधिकृत्य तत्र तिथ्यादीनां साधनमपि अध्यायेऽस्मिन् वा अधिकारेऽस्मिन् वर्णितं वर्तते। पुनः तदनन्तरं त्रिप्रश्नाधिकारः वर्तते। तत्र त्रिप्रश्नाधिकारस्य प्रयोजनावसरे भास्करेण वक्ष्यते यत् दिग्देशकालेर् इत्यादिना तत्र दिग्देशकाल एतान्येव त्रिप्रश्ननाम्ना व्यवह्रियते। तदनन्तरं पर्वसम्भवाधिकारः वर्तते। पर्वसम्भवाधिकारे तत्र कदा ग्रहणं भविष्यति, कियन्मिते सरे विद्यमानत्वे सति ग्रहणस्य सम्भावना भवति इत्यस्यापि वर्णनम् अस्मिन्नेव अधिकारे वर्तते। तदनन्तरम् आयाति चन्द्रग्रहणाधिकारः, ततः सूर्यग्रहणाधिकारः। चन्द्रग्रहणे कानि च उपकरणानि सन्ति येषां साहाय्येन ग्रहणस्य साधनं भवति। तदनन्तरम् आयाति सूर्यग्रहणाधिकारः, अर्थात् सूर्यग्रहणसाधनार्थं कानि च उपकरणानि सन्ति येषां साहाय्येन तत्र सूर्यग्रहणस्य साधनं भवेत्, सूर्यग्रहणं तु अस्फुटत्वं भजेत्। तदनन्तरं ग्रहच्छायाधिकारः इत्यनेन प्रकारेण पाताधिकारं यावत् अनेन प्रकारेण 13 अधिकाराः वर्णिताः सन्ति। तदनन्तरम् आयाति गोलाध्यायः, अर्थात् सिद्धान्तशिरोमणिग्रन्थस्य चतुर्थो भागः गोलाध्यायो वर्तते। ग्रन्थेऽस्मिन् 15 अध्यायाः सन्ति।
भास्कराचार्यः स्वग्रन्थस्य प्रशंसाम् एवं करोति यत् गोलं श्रोतुं यदि तव मतिर्भास्करीयं शृणुत्वं नो संक्षिप्तो न च बहुवृथा विस्तरः शास्त्रतत्त्वं लीलागम्यः सुललितपदः प्रश्नरम्यः स यस्माद् विद्वन् विद्वत्सदसि पठतां पंडितोक्तिं व्यनक्ति। अयं श्लोकः गोलाध्यायस्य गोलाध्याय 9वें स्थाने वर्तते। अर्थात हे विद्वन्, यदि त्वं गोलम अर्थात गणित ज्योतिषं श्रोतुम् इच्छसि तर्हि भास्कराचार्यस्य कृतिं शृणु। तत् पुस्तकं न तु अतीव संक्षिप्तं वर्तते न च अतीव विस्तरं वर्तते। तस्मिन् ग्रन्थे शास्त्रतत्त्वं प्रतिपादितमस्ति। तस्य ग्रन्थस्य श्लोकाः सुबोधाः सुन्दरपदैः युक्ताः सन्ति, प्रश्नाः मनोरमाश्च सन्ति। यदि विद्वत्सभायां तस्य व्याख्यानं भवेत् तर्हि वक्तुः पाण्डित्यं व्यक्तं भवति। अनेनैव प्रकारेण तत्र भास्करेण गोलस्य प्रशंसा कृता वर्तते यत् यः तस्मात् पूर्वं कस्तु गोलस्य अधिकारी वर्तते, यः तु व्याकरणशास्त्रं जानाति सैव गणितस्य वा गोलस्य अध्ययनं कर्तुं शक्नोति। अस्मिन् गोलाध्याये ये अध्यायाः उप अध्यायाः सन्ति तस्यापि वर्णनं व्याख्यानं मया अत्र क्रियते। अत्र गोलप्रशंसाध्यायः, गोलस्वरूपप्रश्नाध्यायः, भुवनकोशः, मध्यमगतिवासना, छेदिकाधिकारः, ज्योत्पत्तिवासना, गोलबन्धाधिकारः, त्रिप्रश्नवासना, ग्रहणवासना, उदयांतरवासना, शृंगोन्नतिवासना, यंत्राध्यायः, ऋतुवर्णनाध्यायः, प्रश्नाध्यायः, ज्योतिपत्तिश्च एत्यध्यायाः सन्ति। गोलप्रशंसाध्याये आचार्य भास्करेण गोलस्य प्रशंसा क्रियते यत् गोले कानि कानि च तत्त्वानि सन्ति येषां ज्ञानम् अवश्यमेव कर्तव्यम्। यः खलु गणितं न जानाति स तु गोलं नैव तत्र ज्ञातुं शक्यते। अनेन प्रकारेण भास्करेण प्रतिपादितं। भुवनकोशे तत्र भुवनकोशे ये 14 भुवनानि सन्ति, ये समुद्रादयः लवण क्षार सिन्धु उदक ये समुद्राः सन्ति तेषामपि वर्णनम् अस्मिन्नेव अधिकारे वर्तते। मध्यम गतिवासना यद् वर्तते तस्मिन्नेव मध्यमा गति सम्बन्धी ये च विषयाः सन्ति तेषामपि मर्मस्फोटम् आचार्येण अत्र कृतं वर्तते। अस्मिन्नेव क्रमे आचार्य भास्करेण वक्ष्यते यत् इदं चेद् वर्तते अस्माकं अयं वर्तते अस्माकं सौरमण्डलं। तत्तु सौरमण्डलं तस्मिन् वा सौरमण्डलस्य गर्भे भूः न तिष्ठति। कथं? भास्करेण उक्तं यत् यस्मिन् वृत्ते भ्रमति खचरो नास्य मध्यम कुमध्ये। अनेन सिद्ध्यति यत् ग्रहास्तु भूकेन्द्रिका अपितु न अपितु कस्मिंश्चित् अन्ये केन्द्रे भ्रमन्ति। अतः भास्करेण अत्र गाम्भीर्येण उक्तं यत् यस्मिन् वृत्ते ग्रहाः खचराः भ्रमन्ति तस्य केन्द्रं भूकेन्द्रादतिरिक्तं वर्तते। कः वर्तते तत् केन्द्रं वा किं वर्तते तत् केन्द्रं? तस्य स्वरूपं स्वयमेव समायाति यत् सर्वे ग्रहाः सूर्यकेन्द्रिकी कक्षायां भ्रमन्ति। तत्र अत्र अध्यायानां सामान्यपरिचयः मया अत्र संक्षेपेण दीयते। यह वर्तते गोलप्रशंसाध्याय। अस्मिन् अध्याये इदं वर्णितमस्ति यत् ज्योतिषशास्त्रस्य कृते गणितस्य ज्ञानम् अतीव आवश्यकं भवति, यतोहि गणितं विहाय शुभाशुभफलकथनं कथं न भवति। ततः गोलस्वरूपप्रश्नाध्याय। अस्मिन् अध्याये 10 श्लोकाः सन्ति। सर्वेषु प्रश्नेषु पाठकः विविधप्रश्नान् करोति, ग्रन्थकर्ता तेषां समाधानं करोति। तत्र पृथिवी, ग्रह, नक्षत्र, राशिचक्र, रविमार्गादिकानाम् अधिकृत्य विषयप्रतिपादनं प्राप्यते। तत्र भुवनकोशे समग्रा सृष्टिः वर्णिता वर्तते। विश्वस्य कीदृशं स्वरूपं, पृथिव्यादीनां कीदृशी स्थितिः इदं सर्वमस्मिन् अध्याये प्राप्यते। पृथ्वी क्रमशः चंद्र, बुध, शुक्र, सूर्य, कुज गुरुभिः नक्षत्रैश्च परिवृत्ता वर्तते। अस्याः न कोऽपि आधारः अपितु इयम् आत्मशक्तिभिश्च स्थिरा वर्तते। अस्या उपरि समग्रा सृष्टिः प्राणिजनाः पर्वतादिकाः तिष्ठन्ति। अस्मिन् अध्याये भूमिमापनस्य विधिः अपि वर्णिता अस्ति। अस्मिन्नेव अधिकारे आचार्य भास्करेण उक्तं यत् आकृष्टशक्तिश्च महि स्थिता यत् खस्तं गुरुं स्वाभिमुखं स्वशक्त्या आकृष्यते तत् पततीव भाति समे समन्तात् स्वपतित्वं खे।
अस्मिन्नेव श्लोके आचार्य भास्करेण तत्र न्यूटन महोदयात् पूर्वमेव आकर्षण शक्ति इत्यस्य प्रतिपादनं कृतम्। ततः वर्तते मध्यम गतिवासना। अस्मिन् अध्याये सूर्यचन्द्रयोः ग्रहाणाञ्च गतिः वर्णिता। पृथिव्यामुपरि वायोः सप्तताराणां चर्चा विद्यते। वायोः प्रभावात् सर्वेषां पिण्डानां गतिः भवति। पुनश्च सौरवर्षस्य चान्द्रमासस्य अधिमासस्य वर्णनं प्राप्यते। अर्थात् अनेन प्रकारेण अधिमासस्यापि वर्णनं भवति। ततः वर्तते ज्योत्पत्तिवासना। अस्मिन् अध्याये 6 श्लोकाः सन्ति, येषु त्रिकोणमितिः वर्णिता वर्तते। ततः छेदकाधिकारः, ततः गोलबन्धाधिकारः। अस्मिन् अध्याये काष्ठगोलकमाध्यमेन पृथिव्याः तस्याः केन्द्रात् यष्टिं कृत्वा तस्याः उपरि वृत्तं कृत्वा चन्द्रादिकानां कक्षायाः प्रदर्शनं सम्भाव्यते। अनेन ज्योतिषस्य अध्येतारः विषयज्ञानं कर्तुं शक्नुवन्ति। पुनश्च अयनांश क्रान्ति सरप्रभृतीनां विषयाणां प्रतिपादनं वर्तते। पुनः वर्तते त्रिप्रश्नवासना। अध्यायेऽस्मिन् सूर्योदयस्य कालज्ञानं, दिनमानस्य ज्ञानं, भूमध्यरेखायां दिनरात्र्योः समानकालस्य विवेचनं, पृथिव्याः उत्तरध्रुवे दक्षिणध्रुवे च कालस्य ज्ञानं, चन्द्रमसि रात्रिदिनयोः कालमानम्, इदं सर्वं प्रतिपादितं वर्तते। एतदतिरिक्तं राशीनाम् उदयस्य विषये, अक्षांशबोधस्य च विषये प्रतिपादनं प्राप्यते। तत्र ग्रहणवासना दिक्कर्मवासना च। एतयोः अध्याययोः सूर्यग्रहणं कारणपूर्वकं प्रतिपादितम् अस्ति। अत्र चन्द्रस्य भ्रमणं, सूर्यबिम्बस्य सम्मुखं चन्द्रबिम्बस्य उपस्थितिः कारणरूपेण स्फुटत्वेन वर्णितं वर्तते। पुनः वर्तते शृङ्गोन्नतिवासना। अस्मिन् अध्याये चन्द्रम् अधिकृत्य वर्णनं प्राप्यते। अत्र चन्द्रकलाः कथं भवन्ति इति वर्णितम् अस्ति। ततः वर्तते यन्त्राध्यायः। कालस्य वा सूक्ष्मकालस्य ज्ञानाय यन्त्राणाम् आवश्यकता भवति। अस्मिन् अध्याये वर्णितानि यन्त्राणि सन्ति गोलयन्त्रं, नाडीवलययन्त्रं, यष्टियन्त्रं, शङ्कुयन्त्रं, घटीयन्त्रं, चक्रयन्त्रं, चापयन्त्रं, तुर्ययन्त्रं, फलकयन्त्रं, धी इत्यादीनि। एतेषां ज्ञानमेव कर्तुं शक्नोति यः खलु पाठः पठिष्यति। तदनन्तरम् एतेषां यन्त्राणां निर्माणविधिः अपि तेषां प्रयोगश्च अध्यायेऽस्मिन् वर्णितः वर्तते। ततः वर्तते ऋतुवर्णनम्। अयम् अधिकारः वा अयम् अध्यायः ग्रन्थस्यास्य आत्मत्वेन तिष्ठति। अर्थात् अस्मिन् अधिकारे साहित्यस्य प्रचुरत्वं सामान्येन दृश्यते। कथं वसंत ऋतोः वर्णनम् आचार्य भास्करेण ललितपदेन कृतमस्ति, अस्यापि व्यवहारः अस्मिन्नेव अध्याये दृश्यते। तत्र केन प्रकारेण 6 ऋतूनां तेषु ऋतुषु कानि कानि कार्याणि भवन्ति तेषामपि विशदविवेचनं, बहुसाधुविवेचनम् आचार्य भास्करेण कृतमस्ति। अत्र ग्रन्थकर्तुः कवित्वं परिलक्षितं भवति अनेन अध्यायेन। ततः वर्तते प्रश्नाध्यायः। अस्मिन् अध्याये ज्योतिषशास्त्रमधिकृत्य प्रश्नाः, तेषां समाधानानि च प्राप्यन्ते। तत्र अहर्गणः, अक्षांश प्रभृति विषयाणां प्रश्नोत्तरमाध्यमेन प्रतिपादनं कृतमस्ति। ततः वर्तते ज्योत्पत्तिः। अस्मिन् अध्याये वा अस्मिन् अधिकारे कोणानां ज्यापरकगणनाः त्रिकोणमिति सिद्धान्ताश्च प्रतिपादिताः सन्ति। एवं भास्कराचार्यस्य सिद्धान्तशिरोमणिग्रन्थस्य ज्योतिषशास्त्रस्य समग्ररूपेण प्रतिपादनं करोति। तत्र आचार्य भास्करः कथयति यत् तत्र ज्यापदेन अर्धज्यैव वेद्या। अर्थात या खलु ज्या भवति, या खलु सिंजनी भवति, या खलु मौर्वी भवति, सा एव अर्धज्यापदेन अभिहितो भवति। तत्र भास्कराचार्यस्य अपरमहत्वपूर्णग्रन्थः करणकुतूहलाख्यः। वस्तुतः अस्य अपरनाम ग्रहागमकुतूहल इत्यपि वर्तते। अस्मिन् ग्रन्थे ग्रहाणां गणनार्थं सरला रीतिः विद्यते। अनेन पञ्चाङ्गप्रकल्पनं सरलतया भवति। अस्मिन् ग्रन्थे 44+ श्लोकाः सन्ति। तथा च 10 अधिकाराः सन्ति। एतेषां विहगावलोकनम् एकं कर्तुं शक्यते। पश्यन्तु तावत् करणकुतूहलाख्यं ग्रन्थं। मध्यमाधिकारः तत्र सन्ति 17 पद्यानि, स्पष्टाधिकारे 23 पद्यानि, त्रिप्रश्नाधिकारे 17 पद्यानि, चन्द्रग्रहणाधिकारे 24 पद्यानि, तत्र सूर्यग्रहणाधिकारे 10 पद्यानि, उदयस्ताधिकारे 16 पद्यानि,
तत्र शृङ्गोन्नत्यधिकारे पञ्चपद्यानि अनेन प्रकारेण पाताधिकारं यावत् पञ्चपद्यानि सन्ति। ततः एवं 10 अधिकाराः अस्मिन् ग्रन्थे ज्योतिषशास्त्रं प्रतिपादयन्ति। अनेनैव ज्ञायते यत् भास्कराचार्यस्य योगदानं कीदृशम् आसीत् ज्योतिषशास्त्रे। तस्य विवेचनं नैव कोऽपि शब्देषु कर्तुं शक्यते, तेषां वर्णनमपि शब्देषु नैव भवितुमर्हति। तेन त्रैराशिकरणार्थं सूत्रं प्रदत्तम्, आकर्षणशक्तेः इत्यस्यापि वर्णनं भास्कराचार्येण प्रथमतया कृतं। यत् आकृष्यते तत् पततीव भाति समे समन्तात् क्वपतित्वं के। तत्र भूमेः आधारपरिकल्पना इत्यस्यापि निरसनं कृतं। केन प्रकारेण? यथात् वायुः स्वभावेन प्रचलति, पर्वताः स्वभावेन स्थिराः सन्ति, तेनैव प्रकारेण इयं पृथिवी अपि स्वभावेन आकाशे स्थितोऽस्ति। अनेन प्रकारेण तेन प्रतिपादितं यत् कीदृशं स्वरूपं, कीदृशं विहङ्गावलोकनं वर्तते ज्योतिषशास्त्रस्य। ज्योतिषशास्त्रात् कानि कानि कार्याणि भवितुमर्हन्ति, केन प्रकारेण तत्र सूक्ष्मकणाद् आरभ्य अनन्तब्रह्माण्डस्य ज्ञानम् अस्मिन्नेव ज्योतिषशास्त्रे वा सिद्धान्तशिरोमणि इत्यानुरोधेन कर्तुं शक्यते इत्यस्यापि विवेचनं तेन कृतं वर्तते। तत्र चेत् पाठस्यास्य सारांशरूपेण अध्ययनस्य इच्छा वर्तते, तर्हि केन प्रकारेण पाठस्यास्य सारांशरूपेण अध्ययनं कर्तुं शक्यते वा का वर्तते पाठस्यास्य सारांशिका? तदा वक्तुं शक्यते यत् दाढ्येन यत् भास्कराचार्यः विशिष्टप्रतिभासम्पन्नः ज्योतिर्विदः आसीत्। तस्य विचारसरणिः पूर्वाचार्येभ्यः भिन्ना आसीत्। सः विविधसिद्धान्तान् प्रतिपादितवान्। तेषु पृथिव्याः आकृष्टशक्तिः विशेषेण उल्लेखनीयः वर्तते। अस्य प्रसिद्धग्रन्थौ सिद्धान्तशिरोमणौ करणकुतूहलाख्यश्च। सिद्धान्तशिरोमणौ चतुर्भागेषु विभक्तोऽस्ति। लीलावती, बीजगणितं, ग्रहगणितं, गणिताध्यायो, गोलाध्यायश्च। ग्रन्थोऽयं ज्ञानस्य आगरः वर्तते। सामान्यविषयैः सह गहनविषयाणां प्रतिपादनं सरलरीत्या भास्कराचार्यः करोति। इयमेवास्य विशेषता वर्तते, परिपूर्णता च वर्तते। इत्यनेन प्रकारेण पाठस्यास्य परिपूर्तिर्भवति। इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।